अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षक राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे रामनारायण
श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्य सम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौळिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्य सम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया
वन्ययामालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसवे त्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं
जानकी नायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका। राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः। पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्। वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका।
राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभूपुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिकावादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौळिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभूपुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिकावादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं
रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केशिहाकंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्
इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो
गस्त्य सम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः। पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्। वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्य सम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः। पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं
अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे
रुक्मिणी रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरिर्जायते सत्वरम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकी नन्दनं नन्दजं सन्दधे विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम् धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः
पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्। वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका। राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केशिहा कंसिहृद्वंसिका वादकः। पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्।
वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे रामनारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षक। राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केशिहा कंसिहृद्वंसिका वादकः। पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्। वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम्। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने
कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका। राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्य सम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः। पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढाबोधवत् प्रोल्लसाद्विग्रहम्। वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो। हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम्। वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम्। इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे सङ्खिणे चक्रिणे रुक्मिणे रागिणे जानकी जानये। वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने ते नमो वंसिने। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवाजिता श्रीनिधे। अच्युतानन्त हे माधवाधोक्षज द्वारकानायका द्रौपदी रक्षका। राक्षसक्षोभितः सीतया शोभितो दण्डकारुण्यभू पुण्यताकारणः। लक्ष्मणेनान्वितो वानरैः सेवितो गस्त्य सम्पूजितो राघवः पातु माम्। धेनुकारिष्टकानिष्टकृद्वेषिणां केसिहा कंसिहृद्वंसिका वादकः। पूतना कोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा।
विद्युदुद्योतवत् प्रस्फुराद्वाससं प्रावृढा बोधवत् प्रोल्लसाद्विग्रहम् वन्यया मालया शोभितोरस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे कुञ्चितैः कुन्तलैः भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो हारकेयूरकं कङ्कणाप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषसस्पृहम् वृत्ततः सुन्दरं कर्तृविश्वम्भरं तस्य वस्यो हरेर्जायते सत्वरम्